ॐ शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। उच्चारणं कुर्मः। वल्याः प्रथममन्त्रतः पुरमेकादशद्वारम् अजस्यावक्रचेतसः अनुष्ठाय न शोचति विमुक्तश्च विमुच्यते एतद्वै तत् अंशः शुचिषद्वसुरन्तरिक्षसत् होता वेदिषदतिथिर्गुरोणसत् नृषद्वरसत्कृतशव्योमसत् अब्जागोचारितजा अद्रिजार्तं बृहत् ऊर्ध्वं प्राणमुन्नयति अपानं प्रत्यगस्यति मध्ये वामनमासीनं
मध्ये वामनमासीनं विश्वे देवा उपासते विश्वे देवा उपासते अस्य विस्रंसमानस्य अस्य विश्रंसमानस्य शरीरस्थस्य देहिनः शरीरस्थस्य देहाद् विमुच्यमानस्य देहाद्विमुक्तमानस्य किमत्र परिशिष्यते किमत्र परिशिष्यते एतद्वै तत् न प्राणेन नापानेन प्राणेन नापानेन मर्त्यो जीवति कश्चन जीवति कश्चन इतरेण तु जीवन्ति इतरेण तु जीवन्ति यस्मिन्नेतावुपाश्रितौ यस्मिन्नेतावुपाश्रितौ एवं मंत्रस्य शब्दार्थाः द्रष्टाः किल न प्राणेन न अपानेन मर्त्यः जीवति कश्चन कश्चन मर्त्यः जीवति परम इतरेण जीवति इतरेण तु जीवति येन जीवति तस्मिन्नेव यस्मिन् एतौ उपाश्रितौ अर्थात पूर्वं यथा यदा सूचितं यदा तस्य प्राणाः उत्क्रामन्ते तस्य कानिचन लक्षणानि भवन्ति देहं दृष्ट्वा इदानीं बहु कालं यावत् न स्थास्यति किञ्चित् कालमेव जीवनमस्ति अन्तिमकालः अस्ति अतः ये केपि पुत्रपौत्रादयः बहिः सन्ति सम्बन्धिनः यान् कानपि आह्वातुम् इच्छति ये दर्शनं द्रष्टुम् इच्छन्ति ते सर्वेपि इदानीम् आगच्छन्तु इति सूचयति कश्चन यः लक्षणानि दृष्ट्वा परिशीलयति एवं एतेन किम् अवगम्यते यत् प्राणाः यान् प्राणान् दृष्ट्वा अवगम्यते ते प्राणाः एव एतस्य मूलतत्त्वम् आत्मा इति आत्मा इति उच्यते तत्र सन्देहः नास्ति यतोहि तादात्म्यं प्राप्य देहपर्यन्तम् आत्मा उच्यते एव परन्तु यथा यथा विवेकः क्रियते यदा यदा अस्माकं विवेकः अग्रे वर्धते तदा तदा तस्मिन् विषये अस्माकं स्पष्टता जायते एव अतः यथा देहेन्द्रियादिकम् एतत्सर्वम् आत्मा नास्ति यद्यपि आत्मत्वेन प्रतीयते स्म तथैव इदानीं श्वसनम् इति प्राणाः यतोहि प्राणाः इति धात्वर्थं पश्यामः तर्हि जीव प्राणधारणे इति धातुः अस्ति धातोः अर्थः अस्ति प्राणधारणं शरीरं तिष्ठति कार्याय भवति अतः तदेव तस्य जीवनमस्ति जीवनं नाम प्राणधारणम् इत्युक्ते प्राणसंयोगः देहेन सह प्राणानां संयोगः अस्ति अतः तस्मात् एव तत्र तस्य जीवनं प्राणधारणं प्राणसंयोगः इति प्राणधारणं तात्पर्यं धारणम् इत्युक्ते किं धारणम् इत्युक्ते धारणार्थं पात्रम् आवश्यकं यथा फलं स्थापयितुं कण्डोलः आवश्यकः पात्रम् आवश्यकम् अतः कण्डोलः पात्रधारणार्थं
फलधारणार्थं पात्रं यथा तद्वत् एवमेव अत्रापि एवं चेत् प्राणाः अत्र शरीरे इति वयं प्राणधारणं यदा पश्यामः, परन्तु वस्तुतः प्राणाः शरीरे एव धृताः न सन्ति, न चेत् शरीरं त्यक्त्वा पुनः प्राणाः गच्छन्ति इति। प्राणानां धारणं कुत्रचित् अन्यत्र वर्तते। तत् अन्यत्र यत्र वर्तते तत् तस्मिन् यस्मिन् एते प्राणाः आधारं प्राप्य तिष्ठन्ति, अर्थात प्राणानाम् अधिष्ठानम्। अधिष्ठानम् अन्ततो गत्वा आत्मचैतन्यमेव ब्रह्म चैतन्यमेव। अतः यदि केचन एवं चिन्तयन्ति प्राणाः एव तस्य एतदेव आत्मा इति, न तु आत्मा सदृशम् अन्यत् किमपि, तदा तदपि दहरमपि नूनमेव इति उपनिषत्सु उच्यते। एतादृशं ज्ञानमपि तस्य दहरम्, अर्थात् बहु अल्पम् अस्ति, न्यूनमेव अस्ति तस्य ज्ञानम्। एवं वास्तविकं ज्ञानं किमस्ति? तदात्म परमात्म तत्त्वम् एव प्राणानामपि आत्मा। अतः एतमेव अंशं सूचयितुम् अत्र इयं श्रुतिः वर्तते। न प्राणेन न च अपानेन। प्राणेन अपानेन कश्चन मर्त्यः जीवति इति नास्ति। प्राणाः गताः मर्त्यः मनुष्यः मृतः इति नास्ति। वस्तुतः इतरेण तु जीवन्ति। इतरेण इत्युक्ते तेन आत्मचैतन्येन तत् एतेभ्यः इतरं भिन्नं पृथक् पृथक् इति तेन जीवन्ति। तेन जीवन्ति इत्युक्ते तस्मिन्नेव एतौ प्राणश्च अपानश्च प्राणापानौ एतौ तस्मिन्नेव आत्मचैतन्ये स्थितौ, अर्थात तदेव अधिष्ठानम् एतयोः इति तात्पर्यम् इति सूचयते। भाष्यं पश्यामः। न प्राणेन न अपानेन न प्राणेन न अपानेन चक्षुरादिना वा चक्षुरादिना वा मर्त्यः मनुष्यः देहवान् कश्चन जीवति जीवति न कोऽपि जीवति न कोऽपि जीवति न हि येषां परार्थानां न हि संहत्यकारित्वात् जीवन हेतुत्वम् उपपद्यते। स्वार्थेन असंहतेन परेण केनचित् अप्रयुक्तम् संहतानाम् अवस्थानं न दृष्टं गृहादिनां लोके। प्राणादीनामपि संहतत्वात् भवितुमर्हति। न प्राणेन न अपानेन। प्राणेन न अपानेन च न प्राणापानादयः पंच प्राणाः सन्ति। प्राणं प्राणः अपानम् उदानं व्यानं समानम् इत्यादयः एते पंच प्राणाः। अतः न प्राणेन न अपानेन प्राणापानमेव मुख्यं भवति। श्वासोच्छ्वासः इति वदामः। श्वासोच्छ्वासः इति प्राणापानम्,
श्वासोच्छ्वासः प्रचलति चेत् जीवति इति वक्तुं शक्यते इति उच्यते खलु। अतः श्वासोच्छ्वासादिना इति तात्पर्यं किं? केवलं प्राणापानः इत्येव, प्राणापानम् इत्येव न, चक्षुरादिना। भगवान् भाष्यकारः यत्र यत्र चैतन्यस्य आत्मनः तादात्म्यं प्राप्यते तत्सर्वम् अत्र संगृहीतं भवति। चक्षुरादिना इति कथनेन समग्र सूक्ष्म शरीरम् इति अस्माभिः अत्र अवगन्तव्यं। पंचप्राणाः, पुनः पंचज्ञानेन्द्रियाणि, पंचकर्मेन्द्रियाणि, मनः बुद्धि इत्यादिकं सर्वम् आहत्य एकेन शब्देन अस्माभिः उच्यते कार्यकरण संघातः। प्राणापानादयः अर्थात चक्षुरादिना इत्युक्ते कार्यकरण संघातेन, समग्रेण कार्यकरण संघातेन, देहेन्द्रिय समूहेन संघेन मर्त्यः, मर्त्यः इत्युक्ते मनुष्यः, मनुष्यस्यैव पर्यायवाची शब्दः अस्ति मर्त्यः। यस्मिन् लोके मृत्युलोके भवति सः, तस्मात् मर्त्यः इति उच्यते। इत्युक्ते तस्य मरणं निश्चितमेव अस्ति। सदा सर्वदा स्मरणीयं, जीवने अन्यत् सर्वम् अनिश्चितं भवितुमर्हति, परन्तु मरणं निश्चितमेव अस्ति। एकस्मिन् दिने निश्चयेन सः गच्छत्येव। अतः मर्त्यः, यस्य मृत्युः निश्चयेन भविष्यति भवति इति मर्त्यः। सः कः? वयं स्मः, मनुष्याः इति। अतः मनुष्याः, मनुष्याः इत्युक्ते किं? केवलं मनुष्याः? देवाः, देवाः तु मनुष्याः न सन्ति, ते तु देवाः सन्ति। अतः पशवः, ते तु मनुष्याः न सन्ति, पशवः तेऽपि सन्ति खलु। अतः भगवान् भाष्यकारः वदति केवलं वयमेव इति न, लोके सर्वेपि ये आत्मानम् अहमेव सर्वज्ञः इति चिन्तयन्ति, अहमेव सर्वशक्तिमान् इति चिन्तयन्ति। अतः अस्माभिः उच्यते केचन तादृशाः भवन्ति लोके, ये किं चिन्तयन्ति? अहं तु जन्म समये अमर पट्टिकां लेखयित्वा आगतवान् अस्मि ब्रह्मणः समीपतः, इत्युक्ते मम मरणं नास्त्येव, तथा तेषां व्यवहारः भवति। तात्पर्यं किम्? एतत्तु कटाक्षेण उच्यते। कोऽपि अमरपट्टिकां लेखयित्वा आगतवान् नास्ति इत्युक्ते सर्वेषामपि मरणं तु भविष्यति एव इति निश्चितम्। अतः यः कश्चन देहधारी वर्तते, पुरुषो वा स्त्री वा मनुष्यः वा देवः वा, एतस्मिन् जगति ब्रह्माण्डे सर्वः अपि देहवान्, सर्वः अपि कश्चन, यः कोऽपि न जीवति, प्राणेन वा अपानेन वा न जीवति, देहेन्द्रियादिभिः चक्षुरादिना न जीवति, न जीवति। एतदेव स्पष्टतया वक्तुं भगवान् भाष्यकारः वदति न कोऽपि जीवति इत्यर्थः। अर्थात् तादृशः कोऽपि नास्ति यः प्राणेन वा अपानेन वा अर्थात् देहेन्द्रियादिभिः जीवति, एवं नास्ति। तर्हि किमस्ति? तद् अग्रे सूचयति। न हि येषां परार्थानां संहत्यकारित्वात् जीवन हेतुत्वम् उपपद्यते। प्रथमम् अत्र कारणं दर्शयति। यदि एवं चिन्तयति तर्हि वास्तवं किं, वास्तविकता का अस्ति तदपि विचारयतु। एतत् सर्वं किमस्ति? देहेन्द्रियादिकं किमस्ति? देहेन्द्रियादिकम् उच्यते इत्युक्ते कार्यकरण संघातः। संघातः, संघः, संघः इत्युक्ते समूहः। इदानीं विद्वांसः वदन्ति संघातस्य परार्थत्वात्, अर्थात् यत् यत् किमपि संघातं वर्तते, सामूहिकं समूहः अस्ति, तत् परार्थत्वात्, परार्थस्य कृते, अन्यस्य कृते। उदाहरणं यथा अस्माभिः गृहादिकं सर्वं निर्मीयते,
गृहं निर्मीयते इत्युक्ते केवलमेकं स्ट्रक्चर् कृतं चेत् तदेव गृहं न भवति। गृहे अन्यानि वस्तूनि अपेक्षितानि भवन्ति। प्रकाशव्यवस्था आवश्यकी, जलव्यवस्था आवश्यकी, भोजनार्थं पाकशाला आवश्यकी, शयनार्थं शयनप्रकोष्ठः आवश्यकः। यदा अतिथयः आगच्छन्ति तर्हि तेषां कृते उपवेष्टुं स्थानम् आवश्यकम्, एकं मीटिंग रूम सदृशं किमपि आवश्यकम्। अतिथयः तिष्ठन्ति तेषां कृते अतिथिप्रकोष्ठः आवश्यकः। पुत्रौ स्तः प्रकोष्ठद्वयं, पुत्राः सन्ति तदनु प्रकोष्ठाः। एवम् एतत् सर्वं तत्र अपेक्षितं भवति। तदेव अस्ति संघातः एकैकम् इत्युक्ते गृहस्य प्रत्येकमपि वस्तु तत्र गणनीयम्। सर्वेषां गणनां कुर्मः चेत् कति वस्तूनि अधिकृत्य एकं गृहमुच्यते। पुनः तस्मिन् गृहे यदि वसति चेत् गृहमुच्यते, न वसति चेत् गृहम् इति न भवति। तदा भूत बंगलो भवति। इत्युक्ते पिशाचानां गृहं, प्रेतानां गृहं। तत्र यः कश्चन मनुष्यः जीवः तत्र नास्ति। भूतपिशाचाः वसन्ति इति जनाः वदन्ति गृहेषु। अर्थात् गृहं, पुनः गृहं निर्मातुमपि कति पदार्थाः अपेक्षिताः भवन्ति। तस्य स्ट्रक्चर निर्माणाय कति वस्तूनि, लोहः इत्यादिकं सर्वम् अपेक्षितं भवति। वज्रचूर्णम्, इष्टिकाः, पाषाणादयः किं किम् अपेक्षितं भवति। पुनः तद् निर्माणायपि कति जनाः इत्युक्ते बहुविधं साहाय्यम् अपेक्षते। तत्सर्वमेव उच्यते संघः। यदि कश्चन गृह निर्माणाय कॉन्ट्रैक्टर स्वीक्रियते तर्हि सः कॉन्ट्रैक्टर गृहं निर्माति, सः निर्माता स्वस्य कृते अथवा अन्यस्य कृते, परार्थाय गृहस्वामिनः कृते। तद् गृहं यत् निर्मितं कस्य कृते, परार्थाय गृहस्वामिनः कृते। सर्वाणि अपि वस्तूनि गृहस्य पाकशालायाः सर्वाणि वस्तूनि कस्य कृते, गृहस्वामिनः कृते। एकैकमपि अतः उच्यते परार्थाय। यथा अस्माकं समीपे वाहनमस्ति, कार्यानमस्ति, कार्यानं वाहनं, तस्मिन् वाहने कतिविध वस्तूनि सन्ति आहत्य तस्य टायर इत्यादिकं सर्वं नेमि, अथवा इदानीं तु अन्तर्नेमिं विना अपि नेमि भवति। न चेत् नेमि, अन्तर्नेमि, टायर, ट्यूब, पुनः इंजिन्स् इत्यादिकं सर्वं पश्यामः चेत् कति वस्तूनि तत्सर्वं मेलयित्वा एकं कार् भवति, एकं वाहनं भवति, रथः एकः भवति। तत्सर्वं कस्य कृते, परार्थाय, रथस्वामिनः कृते। यः स्वामी अस्ति तस्य सेवायाः कृते भवति। तदेव उच्यते संघः, संघातः। अतः संघातस्य परार्थत्वं भवति। अन्यस्य कृते तत्र हेतुः अस्ति, निमित्तमस्ति। तदेव अत्र उच्यते नहि येषां परार्थानां संहत्यकारित्वात् जीवन हेतुत्वम् उपपद्यते। अर्थात एते ये परार्थाः सन्ति, परार्थानाम् अन्यस्य अर्थे एते ये सन्ति, अर्थात एतानि सर्वाणि वस्तूनि एतेषां संहत्यकारिता। संहत्य, संहत्य अर्थात एकीकरणम्, एकीकृतत्वम्, एकीकृतं यदस्ति तस्य संहत्यकारिता। संहत्यकारिता एषा अर्थात तेषाम् एकत्र आगमनम्, एकत्र भवनं किमस्ति, तस्मात् जीवन हेतुत्वं न उपपद्यते। यदि तस्मात् जीवन हेतुत्वम् उपपन्नं भवति चेत् गृह निर्माणानन्तरं वास्तुपूजनस्य आवश्यकता का अस्ति। पुनः वयम् इदानीं गृहप्रवेशं कुर्वन्तः स्मः, भवन्तः आगच्छन्तु, का आवश्यकता, गृहनिर्माणानन्तरं स्वयमेव तत्र कोऽपि उपविशति तस्मिन् गृहे। एते एव अर्थात गृहपदार्थाः एव तस्य गृहस्य स्वामिनः भवन्तु, ते एव उपविशन्तु इति। वयं कथं तत्र गच्छामः, एवं तु नास्ति एव।
अर्थात परार्थम यत्किमपि अस्ति तत्सर्वं परार्थस्य कृते अन्यस्य कृते एव भवति, न तु तेषां कृते। कार्यानं निर्मितम्, इदानीं कार्यानं किं चिन्तयति, अस्तु इदानीम् अहं स्वयमेव गच्छामि, अतः कार्यानस्य कश्चन स्वामी न अपेक्षितः, कार्यानं स्वयमेव गमनागमनं करोति, गच्छति, अटनं करोति, एवमस्ति वा? नास्ति। यावदपि ऑटोमेटिक भवति, परन्तु तत्र तस्य स्वामी अपेक्षितः अस्ति। तद् ऑटोमेटिक स्थापयितुमपि स्वामी अपेक्षितः अस्ति, तदर्थमपि। अर्थात् एकमपि तादृशं साधनं तेषां संहतिः एकत्रीकरणं तेषां स्वस्य कृते नास्ति। येषां परार्थानां संहत्यकारित्वात् जीवन हेतुत्वं हि न उपपद्यते। अर्थात एकत्र आगतं तस्मादेव जीवन हेतुत्वम् अस्ति। इत्युक्ते एकं गृहं निर्माय इदानीं गृहं प्रविशामः, इतः परम् अस्माकं मरणं न भविष्यति खलु। यतोहि गृहं निर्मितम्, इतः परम् अस्माकं मरणं नास्ति, मृत्युः नास्ति। इत्युक्ते तद् गृहम् अस्माकं जीवनस्य कृते कारणं नास्ति, सुखेन जीवितुं कारणमस्ति। सुखपूर्वकं जीवनं यापयितुं शक्नुमः। वृष्टेः रक्षणं भवेत्, आतपात् रक्षणं भवेत्, हिंसक प्राणिनः सन्ति तेभ्यः रक्षणं भवेत्, सुखेन स्थातुं शक्नुमः। बहिष्टात् सर्वं कीलयित्वा अन्तः सुखेन तिष्ठामः, सुखपूर्वकं निद्रा प्राप्यते, भयं नास्ति, तत्सर्वम् अस्ति, परन्तु तेन मरणं न प्राप्स्यते इति नास्ति। इत्युक्ते तेनैव जीवनम् इति नास्ति। गृहे वसति तस्य कृते अपि वैद्यः आवश्यकः भवति, चिकित्सकः आवश्यकः भवति, तस्य कृते अपि कदाचित् एम्बुलेन्स् आवश्यकं भवति। न चेत् गृहमस्ति, इदानीं हास्पिटल् न आवश्यकम्, एम्बुलेन्स् न आवश्यकं, वैद्यः न आवश्यकः इति कस्यचित् अपि नास्ति। अर्थात् येषां परार्थानां संहतिः यदस्ति, कारित्वं यदस्ति, एकत्रीकरणं यदस्ति, तद् जीवन हेतुत्वम् उपपद्यते इति नास्ति। न जीवन हेतुत्वम् उपपद्यते। स्वार्थेन असंहतेन परेण केनचित् अप्रयुक्तं संहतानाम् अवस्थानं न दृष्टं लोके, गृहादीनां लोके न दृष्टम्। इत्युक्ते स्वार्थेन, स्वार्थेन इत्युक्ते स्वातन्त्र्येण, स्वतन्त्रतया, एवं नास्ति यत् स्वतन्त्रतया, असंहतेन, तस्य अर्थः अस्ति असंहतेन। संहतेन इत्युक्ते एकत्रीकरणम् अस्ति, एकत्रितम् अस्ति। इदानीम् असंहतम् एकत्रीकृतम् अपि यदि एक अस्ति, ततः एकं किमपि वस्तु स्वतन्त्रं नास्ति, सर्वेषां मिलित्वा कार्यमस्ति। गृहे सर्वाणि यानि सन्ति वस्तूनि, तेषां सर्वेषां मिलित्वा कार्यमस्ति, न तु स्वतन्त्रतया एकस्य कस्यचित्। स्वातन्त्र्यं नास्ति। अतः असंहतेन स्वार्थेन परेण केनचित् अप्रयुक्तं, यावत् कालपर्यन्तं कश्चन तादृशः स्वतन्त्रः, गृहे यत् गृहं वर्तते तस्य स्वातन्त्र्यं नास्ति, परन्तु कश्चन स्वतन्त्रः यः तस्य गृहस्य निर्माणं कारयति, यः तस्मिन् गृहे तिष्ठति, द्वारम् अत्र अपेक्ष, गृहं निर्णयं न करोति, न न न अत्र द्वारं न, द्वारं तु अत्रैव भविष्यति। गृहं निर्णयं कर्तुं न शक्नोति, गृहस्वामी निर्णयं कर्तुं शक्नोति। अर्थात् कश्चन एते इत्युक्ते देहेन्द्रियादयः ये सन्ति, देहेन्द्रियादिषु एतेषां तत् स्वातन्त्र्यं नास्ति, परन्तु एतेषां नियन्त्रणाय कश्चन स्वतन्त्रः अपेक्षितः। यः कश्चन स्वतन्त्रः अपेक्षितः सः संहतानाम् अवस्थानं गृहादीनां द्रष्टुं लोके, अर्थात गृहादयः गृहमित्यादिकं यदस्ति तेषां सर्वेषां कृते सञ्चालनाय, तत्र निर्णयाय कश्चन गृहादिभ्यः पृथक्, तेभ्यः भिन्नः एव। इत्युक्ते यः
यत् संहतमस्ति तस्मात् असंहतं स्वतंत्रं यत् स्वतंत्रं किमपि अस्ति तेन असंहतेन स्वातंत्र्येण परेण केनचित् अन्येन अर्थात देहेन्द्रियादि संघातात् पृथक् कश्चन यः वर्तते तेन तेन एव एतेषां देहेन्द्रियाणां सर्वेषां क्रियाकलापः इति अर्थः। यथा गृहादिकं वर्तते गृहादयः स्वयमेव सर्वं कर्तुं न शक्नुवन्ति न चेत् किमस्ति पाकशालायां गृहस्वामी अस्ति वा नास्ति निरन्तरं रोटिका निर्माणं प्रचलति केषां कृते स्वस्य कृते पाकशाला स्वयं चिन्तयति मया महामुभुक्षिता अस्मि इदानीं मया किमपि भक्षणीयं भवति भोक्तव्यं भवति अतः न तथा परेण केनचित् भवति यथा गृहादयः दृष्टाः लोके जगति तथैव तथा प्राणादीनामपि संहतत्वात् भवितुम् अर्हति तेनैव प्रकारेण प्राणादीनां संहतत्वात् अर्थात् संघातेन एतत् एवं अस्माभिः अवगन्तव्यम् इति तात्पर्यम्। अग्रे उच्चारयामः अतः इतरेण एव अतः इतरेण एव संहत प्राणादिविलक्षणेन तु संहतप्राणादिविलक्षणेन तु सर्वे संहताः सन्तः सर्वे संहताः जीवन्ते जीवन्ति प्राणान् धारयन्ति प्राणान् धारयन्ति यस्मिन् संहत विलक्षणे आत्मनि सति यस्मिन् संहतविलक्षणे आत्मनि सति परस्मिन् एतौ प्राणापानौ एतौ प्राणापानौ चक्षुरादिभिः संहतौ उपासितौ संहतौ यस्य असंहतस्य अर्थे यस्य असंहतस्यार्थे प्राणापानादिः स्वव्यापारं कुर्वन् वर्तते प्राणापानैः स्वव्यापारं कुर्वन् वर्तते संहतः सन् सः ततः अन्यः सिद्धः इत्यभिप्रायः। अभिप्रायः न प्राणेन न अपानेन चक्षुरादिना कार्यकरणसंघातेन मर्त्यः कश्चन मनुष्यः जीवति इति तर्हि केन जीवति इतरेण तु जीवति इति इदानीम् इतरेण तु जीवति तत् इदानीं व्याख्यायते अतः अतः यतोहि संघातं यदस्ति तत्सर्वं परार्थस्य कृते अन्यस्य कृते भवति अतः देहेन्द्रियादिकं सर्वं संघातं वर्तते अतः संघातमपि परार्थस्य कृते एव अन्यस्य कृते एव वर्तते अतः तस्मात् प्राणेन जीवति इति वक्तुं न शक्यते अपानेन वा जीवति इति वक्तुं न शक्यते तर्हि इतरेण एव इत्युक्ते संहत प्राणादि विलक्षणेन एतत् यत् संहतम् इत्युक्ते एकत्रितं समूह रूपं वर्तते तत् किं प्राणादिकं सर्वं संहतम् अस्ति अर्थात् संपूर्णमपि देहेन्द्रियादिकं कार्यकरण संघातम् इत्यर्थः एतद् यत् कार्यकरण संघातम् अस्ति तस्मात् विलक्षणम् इत्युक्ते विपरीतं लक्षणम् अस्माभिः बहुवारं शब्दः चर्चितः अस्ति देहेन्द्रियाणां लक्षणं किं देहधर्माः इत्युक्ते चयापचयादिकं सर्वं
देहादिषु वर्तते। देहवृद्धिः, कदाचित् देहस्य क्षयः, जन्म मरणं वर्धनम्, एते षड्भाव विकाराः देहादीनां धर्माः सन्ति। अस्ति, जायते, वर्तते, विपरिणमते, विनश्यति। अपक्षीयते, विनश्यति इत्यादयः एते देहादीनां धर्माः सन्ति। एतेभ्यः विपरीत धर्माः इत्युक्ते इदानीम् अस्ति इदानीं नास्ति इति यस्य कृते वक्तुं न शक्यते। सर्वदा अस्ति। उत्पन्नः इति वक्तुं न शक्यते, यतोहि तस्य उत्पत्तिः नास्ति, तदस्ति एव। उत्पन्नश्चेत् समाप्तिरपि भविष्यति, जातश्चेत् मरणमपि अस्ति। अतः अयं जातः, अयं तु अजः, एतस्य जन्म नास्ति। जन्म नास्ति चेत् अन्ये विकाराः अपि न सन्ति। अतः विपरीतं लक्षणं यस्य सः विलक्षणः। संपूर्णतः देहादिभिः अपेक्षया, देहादीनाम् अपेक्षया, देहादिभ्यः अपेक्षया किमस्ति? विपरीतमेव लक्षणम् एतस्य इति। अतः संहत प्राणादि विलक्षणेन इतरेण अन्येन एते ये संहत प्राणादयः एकत्रागताः प्राणादयः ये सन्ति, अर्थात कार्यकरण संघातेन विलक्षणेन तु सर्वे संहताः सन्तः, अर्थात एकत्रिताः ये एते प्राणादयः सन्ति तेषां जीवनं वर्तते। आत्मा नास्ति चेत् प्राणस्यपि जीवनं नास्ति, यतोहि प्राणस्यपि अधिष्ठानम् आत्मा एव, चैतन्यमेव। इन्द्रियमपि, मनः अपि, बुद्धिरपि, एतेषां सर्वेषां शक्तिः प्राणशक्तिरपि, क्रियाशक्तिरपि, ज्ञानशक्तिरपि, एतत् सर्वमपि आत्मनः एव प्राप्यते। आत्मनः शक्तिरेव तत्तद्रूपेण वर्तते। अतः संहताः सन्तः एते सर्वेपि, यद्यपि एकत्रिताः सन्ति तथापि तस्मात् एव आत्मनः एव जीवन्ति, प्राणान् धारयन्ति। अर्थात प्राणान् धारयितुं मूलं तत्त्वमस्ति चैतन्यम्, आत्मा परमात्मा तत्त्वमेव। यस्मिन् संहत विलक्षणे आत्म असंहत विलक्षणे आत्मनि, यस्मिन् संहत विलक्षणे आत्मनि सति परस्मिन् एतौ प्राणापानौ चक्षुरादिभिः संहतौ उपासितौ। अर्थात यस्मिन् आत्मनि, यस्मिन् आत्मनि इत्युक्ते अयम आत्मा कीदृशः? संहत विलक्षणः। संहत विलक्षणः इत्युक्ते संहतात् विलक्षणः संहत विलक्षणः। संहतं किमस्ति? कार्यकरण संघातम्, इंद्रियादिकं देहेन्द्रियं सर्वं संहतम् अस्ति, संघः। अर्थात देहेन्द्रियादि संघातात् विलक्षणं यदस्ति चैतन्यम् आत्मा, तदस्ति संहत विलक्षणः आत्मा। तस्मिन् संहत विलक्षणे आत्मनि सति इत्युक्ते संहतात् विलक्षणं यत् अयम् आत्मा अस्ति तदात्मा वर्तते चेदेव एतेषां सर्वेषामपि क्रियाकलापम् अस्ति, अन्यथा नास्ति। तद्विना न किमपि संभवति। अतः तदेव मूलम् अधिष्ठान चैतन्यम्। यस्मिन्, यस्मिन् इत्युक्ते संहत विलक्षणे आत्मनि सति तदात्मा अस्ति चेतेव परस्मिन् आत्मनि तस्मिन् एतौ प्राणापानौ, एतौ प्राणापानौ इत्युक्ते न केवलं प्राणः अपानः इति एतद्द्वयमेव, चक्षुरादिभिः सर्वमपि संहतौ। अर्थात चक्षुरादिकम् एतत् सर्वम् अपि यत् संहतं वर्तते, संघः कार्यकरण संघातः अस्ति, एतत् सर्वमपि उपाश्रितौ। अथवा यदा प्राणाः गच्छन्ति तदा
चक्षुरादयः तत्र तिष्ठन्ति अथवा तेपि गच्छन्ति तेन सह। यदा प्राणाः गच्छन्ति तदा चक्षुरादयः अपि तेन सह गच्छन्ति। तेन सह गच्छन्ति इत्युक्ते फॉर एग्जांपल वयं यदा यात्रां कुर्मः तदा तस्मिन् समये पेटिकां सज्जीकुर्मः खलु। पेटिकायाम् एकैकं वस्तु सर्वं स्थापयामः। दन्तकूर्चपर्यन्तं टूथपेस्ट सर्वं स्थापयामः खलु। वस्त्राणि स्थापयामः, फेनकं स्थापयामः। तथैव प्राणाः यदा गच्छन्ति तर्हि तस्मात् पूर्वं सर्वं स्वीकृत्य गच्छन्ति। अतः चक्षुरादि इन्द्रियाणि मनः बुद्धि एकैकं कृत्वा सर्वमपि एकैकं सर्वं संहत्य गच्छन्ति। सर्वं स्वीकृत्य एते प्राणाः गच्छन्ति। पेटिकां सम्पूर्णं कीलयित्वा अनन्तरं पेटिकां स्वीकृत्य गच्छन्ति। इत्युक्ते पूर्णसूक्ष्मदेहः गच्छति। एकं किमपि तत्र तिष्ठति, अन्ये सर्वे अरे रे रे सः कुत्र गतः, दशमः कुत्र इति न भवति। सः कुत्र इति प्रश्नः तत्र न। सर्वेपि अर्थात् सर्वान् संहत्य गच्छति, सर्वान् स्वीकृत्य गच्छति। अतः चक्षुरादिभिः संहतौ उपासितौ यस्मिन् एतौ प्राणापानौ उपासितौ सह तौ प्राणापानौ चक्षुरादिभिः सह तत्रैव तस्मिन् परमात्मनि एव तिष्ठन्ति, तस्मिन्नेव सन्ति। तदेव यस्य असंहतस्य अर्थे प्राणापानादि स्वव्यापारं कुर्वन् वर्तते। प्राणापानादि प्राणस्य व्यापारम् अपानस्य व्यापारम् एतेषां सर्वेषां व्यापारं यदस्ति एते कुर्वन्तः सन्ति तत्सर्वं कुत्र कस्य कृते, स्वस्य कृते नैव, यस्य आत्मनः कृते। तस्य इत्युक्ते सर्वः अपि व्यापारः नाम यदा स्वादेन्द्रियं किमपि स्वादं गृह्णाति, अहह बहु उत्तमम्, अहो सम्यक् स्वादः भवति, सम्यक् निर्मितवती इति यदा वदामः तर्हि तेन कः प्रसन्नः भवति? स्वादेन्द्रियं प्रसन्नं भवति वा? यदि मनः प्रसन्नः इति उच्यते चेत् मनः अपि अन्यस्य कृते कार्यं करोति। अन्यस्य ऑर्डर मनः दर्शयति। अतः यथा मैनेजर स्वामिनः ऑर्डर दर्शयति तर्हि मनः अपि किमस्ति? मैनेजर एव, बुद्धिरपि मैनेजर एव अस्ति। एतेषामपि सर्वेषाम् एषा सेवा तु कस्य कृते अस्ति? आत्मनः, मम कृते अस्ति। तस्य कृते एव सेवा अस्ति। अतः एते सर्वेपि इत्युक्ते प्राणः स्वव्यापारं कुर्वन् वर्तते तस्य कृते असंहतस्य अर्थे। असंहतः कः? संहतः कः इति कार्यकरण संघातः। असंहतः कः? तेभ्यः विलक्षणः आत्मा यस्मिन् एतत् सर्वं स्थितं तस्य अर्थे प्राणस्य व्यापारः अपानस्य व्यापारः सर्वेषां व्यापारः अर्थात् एते सर्वे स्वस्वव्यापारं कुर्वन् सर्वः अपि कुर्वन् वर्तते, सर्वे कुर्वन्तः सन्ति इति। संहतः सन् एते कथं कुर्वन्ति? एकत्रिताः सन्तः। अतः सर्वे मिलित्वा भारम् उन्नयन्ति। तस्मात् एतेभ्यः इत्युक्ते प्राणापानादिभ्यः कार्यकरण संघातेभ्यः ततः अन्यः एव अयमात्मा सिद्धः इति। इदानीम् अस्माकं मनसि किञ्चिन्मात्रमपि सन्देहः वर्तते? इन्द्रियम् एव अहमिति, देहः एव अहमिति, बुद्धिरेव अहमिति, अथवा प्राणाः गच्छन्ति चेत् गतः, प्राणाः सन्ति चेत् अस्ति इति यदा उच्यते तदा प्राणाः एव अहमिति न। प्राणाः अपि मयि सन्ति, सर्वमपि मयि अस्ति। अहं तेभ्यः पृथक् इति ततः अन्यः सिद्धः इति एतस्य मन्त्रस्य अभिप्रायः।
अग्रे पश्यामः। इदानीं पश्यतु, हन्तत इदं प्रवक्ष्यामि इति मन्त्रस्य आरम्भः अस्ति। तत्र हन्त शब्दः अहो इति आश्चर्यसूचकः शब्दः अस्ति। इत्युक्ते श्रुतिः अत्र किं वक्तुम् इच्छति? श्रुतेः स्वरूपं किं? श्रुतिः इत्युक्ते माता। श्रुतिः इति माँ उच्यते, माता उच्यते। अतः वेदमाता इति सर्वत्र शब्दप्रयोगः क्रियते। श्रुतिः इति माता। माता कीदृशी भवति? करुणायाः साक्षात् मूर्तिः, करुणामूर्तिः भवति। पुत्राणां कृते सर्वदा चिन्तिता भवति, सन्ततीनां कृते सर्वेषां कृते निरन्तरं चिन्ता। स्वस्याः अनारोग्यं चेदपि पुत्रस्य कृते सर्वं कर्तुं सर्वदा सज्जता। एवं माता इति करुणामूर्ति उच्यते, करुणामयी। तो श्रुतिः माता अस्ति। इयं माता एतस्याः सन्ततिः वयम्। अतः अस्माकं कृते इयं श्रुतिः, करुणामयी श्रुतिः निरन्तरं बोधयति। कदाचित् प्रेम्णा, कदाचित् कोपेन क्रोधेन, कदाचित् दृष्टान्तेन उदाहरणेन, हे पुत्रक विचारय, शृणु, एवं मा कुरु, एवं करणीयम्, एवं करोति चेत् एवं हानिः भवति। प्रेम्णा एवम् एव करोतु उक्तं किल, एवमपि माता वदति। अतः माता सर्वविध प्रयासं करोति। तथैव श्रुतिः अपि अत्र करुणामयी माता अस्ति। एषा माता यथा माता पुत्रं प्रबोधयितुं जागरयितुं सर्वविध प्रयासं करोति, तथैव एषा श्रुतिरपि। श्रुतेः अत्र एकः एव आशयः अस्ति। कः आशयः? यत् जीवः कथमपि जागृतः भवेत्। सर्वे जीवाः जागृताः भवेयुः। संसारे कष्टं प्राप्नुवन्ति, रोदनं कुर्वन्ति, मया सोढुं न शक्यते। पुत्रः रोदनं करोति चेत् माता सोढुं शक्नोति वा? अतः माता किं चिन्तयति? एतस्य कथंचित् अपि बुद्धिः परिवर्तिता भवेत्, शुद्धा बुद्धिः भवेत्, कथंचित् अपि अवगच्छेत्, न अवगच्छति इति। अतः माता तदर्थं निरन्तरं बोधयति, दृष्टान्तं द्वारा भिन्न भिन्न रूपेण। एवमेव श्रुतेः अपि आशयः अस्ति, जीवाः कथमपि सर्वे ते जागृताः भवेयुः इति। इदानीं पुनः मरणोत्तरकाले जीवस्य का गतिः इति। जीवन समये जीवति यावदपि उच्यते न शृणोति, अतः वदति पश्यतु मरणं तु भविष्यति एव। वयं पश्यामः सर्वः अपि श्मशानं गच्छति। एकस्मिन् दिने सर्वेषां गमनं भवत्येव इति अस्माकं समीपे साक्षात् अस्ति। एवमेव अस्माकमपि एकस्मिन् दिने गमनं भविष्यति एव। तद् गमनं भवति चेत् अनन्तरं का गतिः भवति? यदि सम्यक् व्यवहारः न कृतः चेत् तेन किं प्राप्यते? एवं श्रुतिः इदानीं तत् सूचयति। मरणोत्तरानन्तरं मरणोत्तरकाले का गतिः इति श्रुतिः अत्र निरूपयति। तत् निरूपयितुं हन्त इति पदप्रयोगेन सावधानं करोति। अरे रे अहो सावधानाः भवन्तु इति वक्तुम् इच्छति श्रुतिः। एकवारं उच्चारणं कुर्मः। हन्तत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनम् यथा च मरणं प्राप्य आत्मा भवति गौतम।
हन्त इदं इदं प्रवक्ष्यामि प्रवक्ष्यामि गुह्यं गुह्यं सनातनं ब्रह्म सनातनम् यथा च यथा च मरणं प्राप्य आत्मा भवति भवति गौतम हन्त ते इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनं यथा च मरणं प्राप्य आत्मा भवति गौतम। सर्वाणि पदानि स्वतन्त्राणि सन्ति, केवलम् अन्त इति उद्गारवाचकमस्ति। ते इति तत्र सन्धिः आसीत्, त इति ते इदं त इदम् इति का सन्धिः, कः सन्धिः वर्तते? ते इदम् इत्यत्र त इदं हयवादेव अयादि सन्धिरस्ति। लोपशाकल्येन शाकल्यस्य इत्यनेन तत्र न दृश्यते इति, अतः अस्तु। अन्वयः अपि बहु सरलः अस्ति। हन्त इति सम्बोधनम् इति पदं प्रथमं हन्त ते इदं प्रवक्ष्यामि। ते इदम् इत्युक्ते गुह्यं सनातनं ब्रह्म। हन्त ते इदं गुह्यं सनातनं ब्रह्म प्रवक्ष्यामि। हे गौतम, मरणं प्राप्य आत्मा यथा भवति, मरणानन्तरम् आत्मनः यत् स्वरूपं भवति इति तात्पर्यं। यथा भवति इति अन्वयः। शब्दार्थं पश्यामः। हन्त हन्त इत्युक्ते अहो इति आश्चर्यवाचकमस्ति। अहो हे गौतम, हे गौतम इति नचिकेतसः कृते सम्बोधनमस्ति। हे नचिकेतः, हे गौतम। अत्र सम्बोधनस्य उपयोगम् एकवारं कर्तुं शक्नुमः, द्विवारं कर्तुं शक्नुमः, अथवा आदौ कर्तुं शक्नुमः, उत मध्येपि कर्तुं शक्नुमः। यथा हे गौतम, हे नचिकेतः, ते ते इत्युक्ते तुभ्यं, तव कृते इत्यर्थः। तुभ्यम् इदम्, इदम् इत्युक्ते एतत्। एतत् इत्युक्ते सर्वनाम शब्दः अस्ति। इदं सर्वनाम शब्दस्य प्रयोगः कदा क्रियते? यदा पूर्वमेव इत्युक्ते नातिदूरं, पूर्वं, शीघ्रमेव, पूर्वमेव, गतमेव यस्य नाम्नः उपयोगः कृतः भवति, तस्य कृते एव सर्वनाम शब्दस्य उपयोगः। इत्युक्ते पूर्वमन्त्रे किमासीत्? यस्मिन्नेतौ उपाश्रितौ। यस्मिन्नेतौ उपाश्रितौ, यस्मिन्, यस्मिन् इत्युक्ते तदेव, तस्मिन् परमात्मनि इत्युक्ते इदम्, इदम् इत्युक्ते यस्मिन् प्राणापानौ उपाश्रितौ तत् इदम्। गुह्यं, गुह्यम् इत्युक्ते गोप्यं। सनातनं, सनातनम् अर्थात् चिरन्तनं। ब्रह्म, ब्रह्म इत्युक्ते चैतन्यं, सर्वाधिष्ठानं। प्रवक्ष्यामि, प्र इति उपसर्गपूर्वकं प्रवक्ष्यामि। प्रवक्ष्यामि इत्युक्ते प्रकर्षेण कथयिष्यामि अथवा कथयिष्यामि इति पर्यायवाची शब्दः, पर्यायवाची पर्याप्तं। मरणं प्राप्य, मरणं प्राप्य इत्युक्ते देहं त्यक्त्वा। आत्मा, आत्मा इत्युक्ते जीवात्मा, न तु अत्र अद्वयः आत्मा। अत्र गमनागमनं यदा निर्दिश्यते तदा जीवात्मनः गमनागमनं, न तु परमात्मनः इति। तद् अग्रे यदा विषयः भवति चिन्तयामः। आत्मा जीवात्मा यथा भवति, यथा भवति इत्युक्ते संसरणं तस्य यथा भवति, अतः यथा संसरति इति तात्पर्यं। या गतिः भवति इत्यर्थः। तथा तत्प्रकारं तत् प्रवक्ष्यामि, तत् कथयिष्यामि इत्यर्थः इति अर्थः अस्ति। भाष्यं पश्यामः। बहु सरलमस्ति, शीघ्रं समाप्तं भविष्यति।
हन्त इदानीं पुनरपि अन्त इदानीं पुनरपि ते तुभ्यं ते तुभ्यं इदं गुह्यं गोप्यं ब्रह्म सनातनं चिरन्तनं प्रवक्ष्यामि इदं गोप्यं ब्रह्म सनातनं प्रवक्ष्यामि यत् विज्ञानात् सर्वसंसारो परमः भवति सर्वसंसारो परमो भवति अविज्ञानाच्च यस्य अविज्ञानस्य मरणं प्राप्य मरणं मरणं प्राप्य यथा आत्मा भवति यथा यथा आत्मा भवति भवति यथा संसरति तथा शृणु हे गौतम यथा संसरति तथा शृणु गौतम हन्त हन्त इति अहो अरे रे इदानीं पुनरपि ते इत्युक्ते तुभ्यम् इत्युक्ते तुभ्यम् अहम् इदानीं पुनः यत् वदन्ति आसम् तदेव पुनः वदन्ति अस्मि किमिति किं वदन्ति आसम् तदात्मस्वरूपं कीदृशमस्ति गुह्यम् इदं गुह्यम् गुह्यम् इत्युक्ते गोप्यम् गोप्यम् इत्युक्ते अत्र गोप्यं तथा नास्ति यथा जनाः धनं गोपयन्ति तथा अयं गोपनीयः नास्ति परन्तु किम् अस्ति अयं स्वयं तथा गूढः अस्ति यतोहि अस्माकं ज्ञानं न भवति इदानीं वयमेव चिन्तयामः अयम् आत्मा कार्यकरणसङ्घातात् विलक्षणः अस्ति इति सिद्धं खलु देहेन्द्रियादिभ्यः विलक्षणः अस्ति विपरीतधर्मः अस्ति इति निश्चितं खलु परन्तु एतावता किम् आसीत् एतस्य विलक्षणता अस्माकं संज्ञाने न आसीत् एव मम जन्म नास्ति इति इतोपि कस्यापि निर्णयः अस्ति वा भवताम् एकस्यपि एवं निर्णयः अस्ति वा मम जन्म नास्ति अहम् अजः इति पुरुषः अजः महिला अजा चिन्तयति वा अजः चिन्तयति उत्तरम् अपेक्षितमस्ति सोनाली किं चिन्तयति अहम् अजा अहम् अजः अजः हाँ प्रश्नः अवगतः किल अहम् अजा उत अहम् अजः कः निर्णयः अस्माकम् अजः अजः किमर्थम् लिङ्गं नास्ति लिङ्गमपि देहधर्मः न तु आत्मनः अतः अजः इति निर्णयः एकं तु मम जन्म नास्ति अथवा मम महिलायाः जन्म नास्ति एवं न मम जन्म नास्ति इत्युक्ते न च महिला न च स्त्री न च पुरुषः नाहं स्त्री नाहं पुरुषः नाहं देहः नाहम् इन्द्रियाणि नाहं मनः नाहं बुद्धिः इति निर्णयः यस्य दृढनिर्णयः अस्ति सः निर्णयः एषः निर्णयः कदा प्राप्तः एतस्मात् पूर्वं किमर्थं न प्राप्तः किं कुत्रचित् दूरे आसीत् वा नैव मयि एव अहमेव तथापि अहं स्वात्मानं एतावता अवगन्तुं न शक्तवान् अतः अयम् आत्मा अहं स्वयमपि निगूढः आसम् तस्मात् गोप्यः इति बहुवारं कथनेनपि शीघ्रतया अवगन्तुं न शक्यते अवगतम् इति भवति परन्तु तथापि अवगतं न भवति तथा अयम् आत्मा गुह्यं गोप्यं ब्रह्म सनातनम् इत्युक्ते यदानीं ज्ञातवन्तः तदा ब्रह्म अस्ति यदा ज्ञातं नास्ति तदा ब्रह्म नासीत् इति नास्ति सनातनम् अस्ति सदा सर्वदा सदा भवः सर्वदा चिरन्तनम्
अर्थात तम चिरंतनम आत्मानं गोप्यमिदानीं पुनः कतिवारम् उक्तवती श्रुति वदति पुनः ते प्रवक्ष्यामि प्रकर्षेण पुनः इत्युक्ते इदानीम् उपरिष्टात् एवमेव सरलतया वदामि इति न प्रकर्षेण वदिष्यामि किं यत् विज्ञानात् सर्वसंसारोपरमः भवति अर्थात एकवारम् एतम् आत्मतत्त्वं यदि अभिजानाति प्रत्यक्षीकरोति साक्षात्कारं करोति अनन्तरं सर्वः अपि संसारः निर्गतः भवति संसारेभ्यः उपरामं प्राप्नोति इति अविज्ञानाच्च यदि न ज्ञातं तर्हि किं भवति ज्ञातं चेत् संसारात् उपरमणं न ज्ञातं चेत् किम् यस्य मरणं प्राप्य यस्य अविज्ञानात् यस्य ज्ञानं न प्राप्तं चेत् मरणं प्राप्य अयमात्मा यथा भवति इदानीं यः साक्षात्कार कृतः अस्ति तस्य कृते सूक्ष्मदेहस्य अस्तित्वम् अस्ति वा नास्त्येव अतः यस्य ज्ञानं नास्ति तस्य कृते सूक्ष्मदेहयुक्तमेव अहम् इति अतः सूक्ष्मदेहयुक्तः यदि अहम् इति चिन्तयति तर्हि सः सूक्ष्मदेहयुक्तः इत्युक्ते कः जीवः अतः यथा आत्मा भवति इत्युक्ते अयं जीवः यथा स्वरूपं प्राप्नोति यथा संसरति यथा तस्य संसरणं भवति इत्युक्ते एकस्मात् परिवारात् अन्यत् परिवारं गच्छति एकस्मात् देहात् अन्यत् देहं प्राप्नोति एकस्मात् नगरात् अन्यत् नगरं गच्छति एकस्मात् देशात् अन्यत् देशं गच्छति तथैव एकस्मात् लोकात् अन्यत् लोकं गच्छति लोकात् लोकं तस्य यात्रा भवति अतः यत्र यत्र सर्वः अपि क्रमशः गच्छति इति नास्ति यथा ट्रेन् अस्ति ट्रेन् गच्छति चेत् तस्य यत्र तत्र स्थगनं तत्र तत्र तिष्ठति तथा एतद् नास्ति तस्य साक्षात् गमनम् अस्ति इत्युक्ते डैरेक्ट् फ्लैट् अस्ति तत्रैव तस्मिन्नेव गमिष्यति भवतः कृते एव तत् फ्लैट् अस्ति अन्यस्य कृते नास्ति सर्वस्य कृते स्वस्य स्वस्य वीवीआईपी फैसिलिटी अस्ति गमनाय अतः यत्र यत्र गच्छति यथा भवति संसरति तथा हे गौतम शृणु वदामि इति कथयिष्यामि अग्रिम मंत्र द्वारा सूचयिष्यति इत्युक्ते मंत्रेषु श्रुतिषु यथा उच्यते इह चेदवेदी तथ सत्यमस्ति नो चेदवेदी नो चेदिहावेदी महति विनष्टिः इति केन श्रुतिः अस्ति केनोपनिषदि आगच्छति तत्र आचार्य वदति इह चेत् अथवा श्रुति इह चेदवेदी इति यदि एतस्मिन् जीवने इदानीं सोनाली रूपेण प्रसाद रूपेण जीवनं प्राप्य एतस्मिन् जीवने एव मरणात् पूर्वं यदि अवेति सम्यक् अवगतं चेत् अहं कः इति तर्हि सम्यक् न चेत् नो चेत् इह यदि एतस्मिन् न अवेदीत् यदि न अवगतं चेत् इह न अवेदीत् न अवगतं चेत् किं भवति महती विनष्टि महती विनष्टि अस्ति पुनः पुनः देह प्राप्ति न जाने कुत्र प्राप्ति भविष्यति इति अतः एतस्मिन् जीवने एव एतत् प्राप्तव्यम् इति तात्पर्यम् ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम धन्यवाद स्वामिनः धन्यवाद स्वामी धन्यवाद धन्यवादः